नमो नमः। अधुना श्रीमद् भगवद् गीतायाः अष्टादशाध्यायस्य एकसप्ततिः द्वासप्ततिः च श्लोकद्वयं प्रस्तूयते। श्लोकश्च श्रद्धावानन सूयश्च शृणुयान्दपियो नरः सोऽपि मुक्तः शुभं लोकान् प्राप्नुयात् पुण्यकर्मणाम्। श्रद्धावानन सूयश्च शृणुयान्दपियो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयान् पुण्यकर्मणाम्। यः श्रद्धायुक्तः असूयाविहीनः, अस्य गीताशास्त्रस्य श्रवणं करोति सः मुक्तो भूत्वा पुण्यलोकं पुण्यकर्मणां परिवारम् उत्तमं लोकं प्राप्नोति इति अर्थः। गीताशास्त्रस्य श्रवणेन अपि पुण्यं प्राप्यते इति अर्थः। मनुष्यः पापेभ्यः मुक्तः भवति, पुनश्च यदि तस्य मुक्तिर्न भवति, यदि स अवागमनचक्रे निपतति तथापि स पुण्यकुर्वतां पवित्रात्मनां परिवारे जन्म नीत्वा स्वकीयपुण्यबलेन पुण्याचरणं करोति। बहु सुन्दरतया परमात्मना कथितम्, अर्थात् पुण्यश्रवणस्य फलमपि पुण्यं भवति। यः श्रद्धायुक्तः असूयाविहीनः एतत् शृणोति, श्रवणस्य अपि फलं प्राप्यते, सोऽपि मुक्तः भवति, स दुःखेभ्यः मुक्तः भवति, शुभान् लोकान् प्राप्नोति, पुण्यकर्मणां लोकं प्राप्नोति इति अर्थः। पुनश्च द्वासप्तति श्लोके अपि वर्णितमस्ति, क्वचिदेतत् श्रुतं पार्थ त्वैकाग्रेण चेतसा क्वचित् अज्ञानसम्मोह प्रनष्टस्ते धनञ्जय। क्वचित् एतत् श्रुतं पार्थ त्वैकाग्रेण चेतसा क्वचित् अज्ञानसम्मोह प्रनष्टस्ते धनञ्जय। क्वचित् एतत् श्रुतं, हे पार्थ, यदि कश्चित् अस्य शास्त्रस्य एकाग्रचेतसा श्रवणं करोति, स अज्ञानविरहितः भवति। क्वचित् अज्ञानसम्मोहः, क्वचित् अज्ञानसम्मोहः, कः अपि श्रवणं करोति अज्ञानात् मुक्तः भवति। हे पार्थ, भवान् अपि अज्ञानेन आवृतः आसीत्, अधुना अमृतशास्त्रस्य श्रवणं कृतं, किं शास्त्राणां श्रवणादनन्तरं भवतां मोहः प्रनष्टः इति? हे धनञ्जय, किं सत्यमेतत्? भवतां मोहः दूरीभूतः? अत्र सुन्दरं
चिंतनम प्रस्तुयते, बहुरमणीय परिकल्पना अत्र प्रस्तुयते। यथा गुरुः पाठान्ते प्रश्नाति, हे शिष्यः किं बुध्यते न वा, किं बुध्यते न वा, यत् मया पाठितं किं तत्सर्वं बोधितं, तत्सर्वं ज्ञातं। तथैव महाविष्टः अर्जुनः श्रीकृष्णस्य शरणापन्नः अभवत्, शिष्यत्वं गृहीतवान्। अधुना प्रबोधनस्य पश्चात् शास्त्रोपदेशात् पश्चात् एव महान् गुरुः योगेश्वरः श्रीकृष्णः प्रश्नं करोति, मया सर्वं विस्तृतं कथितं, त्वयापि श्रुतं, किं श्रवणादनन्तरं तव मोहः दूरीभूतः, तव शङ्का दूरीभूता। एतत् एषः प्रश्नः अपि बहु सुन्दरं, बहु सुन्दरः यथार्थः अस्ति। किमर्थं यथार्थम् अस्ति? पाठान्ते यथा गुरुः प्रश्नाति, उपदेशान्ते महान् गुरुः अवतारीपुरुषः श्रीकृष्णः अपि परमभक्तं स्वकीयस्य दिव्यांशम् अर्जुनं शङ्कासमाधानविषये प्रश्नाति। अस्तु एव, नमो नमः।